हरिः ओम्। ॐ आनो भद्राः क्रतवो जन्तु विश्वतो दग्धासो अपरितास उद्भिदाः देवानो यथा सदमिद्वृद्धे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरेजूयतां देवानागुरादिरभिनो निवर्ततां देवानागो सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमस्त्रिधम्मा अर्जमणं वरुणगो सोममस्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेखजन्दन्माता पृथिवी तद्पिताद्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना श्रेणुदं दिष्ण्याजुवं तमीशानं जगतस्तुखस्पतिं धियं जिन्वमवसे उमहे वयं पूखानो यथा वेदसामसद्वृद्धे रक्षिता वायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तार्यक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वामरुताः प्रश्निर्मादराः शुभञ्जावानो विदधे खुजगमयः अग्निजिह्वा मानवाः शूरचक्षसो विश्वे नो देवा अवशागमन्निहा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षर्भिजत्राः स्थिरैरङ्गे तुष्टुवागुंसस्तनु वीर्यसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चक्रा जरसंस्तनूनां पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिखदार्युर्गन्धोः अदितिद्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः सुशान्तिर्भवतु।